जय जय श्री सीताराम, जय बजरंगबली महाराज। प्रिय भक्तों, आप सभी का हमारे YouTube channel पर स्वागत है। प्रिय भक्तों, परमवीर श्री हनुमान जी महाराज का एक सिद्ध मंत्र जानेंगे, जिसे सिर्फ सच्चे मन से सुनने मात्र से ही किसी भी प्रकार की मुसीबत व संकट हो, चाहे वो सन की 7.5 हो या राहु केतु की भयंकर कुंडली की मार, कुछ ही समय में स्वयं बजरंगबली जी हमेशा हमेशा के लिए दूर कर देंगे और सदैव आपकी रक्षा करेंगे। प्रिय भक्तों, आपको बता दें कि प्रभु श्री हनुमान जी महाराज का हर एक मंत्र व चौपाई बहुत ही शक्तिशाली व प्रभावशाली है। जो भी भक्त, स्त्री हो या पुरुष, सच्चे मन से किसी भी एक मंत्र अथवा चौपाई का नित्य जाप करता है या फिर पूरा सुन भी लेता है, तो उस भक्त के जीवन की बड़ी से बड़ी परेशानियां स्वयं बजरंगबली जी हर लेते हैं और भक्तों की बड़ी से बड़ी इच्छा पूरी कर देते हैं। प्रिय भक्तों, आपको जब भी समय मिले, दिन में या रात में, केवल एक बार इस महामंत्र को जरूर सुन लेना। प्रभु श्री हनुमान जी महाराज की कृपा से शीघ्र ही कृपा होगी, जिससे जन्म जन्मांतर की गरीबी व दरिद्रता समाप्त हो जाएगी। प्रिय भक्तों, अगर आप हमारे चैनल पर नए होइएगा तो चैनल को सब्सक्राइब करके कमेंट में जय श्री राम, जय बजरंगबली लिखकर अपनी हाजिरी अवश्य लगा दीजिएगा। आइए बिना देर किए हुए इस महाशक्तिशाली मंत्र को जानें। मंत्र है ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय नमस्तुते। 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 ओम श्री वज्रदेहाय राम भक्ताय वायुपुत्राय। वायुपुत्राय नमस्तुते। ओम श्री वज्रदेहाय राम भक्ताय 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 वायुपुत्राय। वायुपुत्राय नमस्तुते। ओम श्री वज्रदेहाय राम भक्ताय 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 वायुपुत्राय नमस्तुते।